परमात्मने नमः। अथो पंचदशोऽध्यायः। स्त्री पुरुषोत्तमयोग। स्त्री भगवानुवाच ऊर्ध्वमूलमधःशाखमस्मत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुणप्रवरधा विषयप्रवालः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धेन मनुष्यलोके नरोपमस्मेह तथोपलभ्यते नन्तो न चार्ति न च सम्प्रतिष्ठा अस्मत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्गितव्यं यस्मिन् गता निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवरति प्रसुता पुराणी निर्माणमोहजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गै गच्छन्ति मूढा पदमङ्मयं तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्पादनिवर्तन्ते तद्धामं परमं मम ममैवांशो जीवलोके जीवभूतः सनातनं मनसष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्वा पृथ्वात्मतिस्परम्